पूर्वं रामतपोवनादिगमनं हत्वा मृगं काञ्चनं वैदेहीहरणं जडायुमरणं सुग्रीवसम्भाषणं बालीनिग्रहणं समुद्रतरणं लङ्कापुरीदहनम् पश्चात् रावणकुम्भकर्णहननम् एतद्धि रामायणम्। ॐ नमो भगवते रामचन्द्राय। पूर्वं रामतपोवनादिगमनं हत्वा मृगं काञ्चनं वैदेहीहरणं जडायुमरणं सुग्रीवसम्भाषणं बालीनिग्रहणं समुद्रतरणं लङ्कापुरीदहनम् पश्चात् रावणकुम्भकर्णहननम् एतद्धि रामायणम्। ॐ नमो भगवते रामचन्द्राय। पूर्वं रामतपोवनादिगमनं हत्वा मृगं काञ्चनं वैदेहीहरणं जडायुमरणं सुग्रीवसम्भाषणं बालीनिग्रहणं समुद्रतरणं लङ्कापुरीदहनम् पश्चात् रावणकुम्भकर्णहननम् एतद्धि रामायणम्। ॐ नमो भगवते रामचन्द्राय। पूर्वं रामतपोवनादिगमनं हत्वा मृगं काञ्चनं वैदेहीहरणं जडायुमरणं सुग्रीवसम्भाषणं बालीनिग्रहणं समुद्रतरणं लङ्कापुरीदहनम् पश्चात् रावणकुम्भकर्णहननम् एतद्धि रामायणम्। ॐ नमो भगवते रामचन्द्राय। पूर्वं रामतपोवनादिगमनं हत्वा मृगं काञ्चनं वैदेहीहरणं जडायुमरणं सुग्रीवसम्भाषणं बालीनिग्रहणं समुद्रतरणं लङ्कापुरीदहनम् पश्चात् रावणकुम्भकर्णहननम् एतद्धि रामायणम्। ॐ नमो भगवते रामचन्द्राय।